नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने शत प्रत्ययांत रूपों के बारे में जानकारी प्राप्त की है। इस पाठ में हम धातुओं के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। गच्छति, पठति, लिखति, वदति इत्यादीनि क्रियापदानि वयं जानीमः एव। तेषाम् अन्यदपि नाम अस्ति तिङन्ताः इति। एते सर्वे तिङ् प्रत्ययान्ताः। सर्वाणि अपि क्रियापदानि धातुतः निष्पन्नानि भवन्ति। संस्कृते प्रायः 2000 धातवः सन्ति। पाणिनिः तान् सर्वान् धातून् 10धा विभक्तवान् अस्ति। वयम् अद्यतनपाठे धातुव्यवस्थां जानीमः। इदानीं भवन्तः सर्वे अपि एकम् एकं क्रियापदं वदन्तु। भवान् वदतु। भवति, वदति, लिखति, लिखति, तिष्ठति, तिष्ठति, गच्छति, करोति, करोति, शृणोति, शृणोति, पठति, पतति, पृच्छति, पृच्छति, अत्र पश्यन्तु। भवति इत्यस्य धातुः भू सत्तायां। वदन्तु। वदति इत्यस्य धातुः वद व्यक्तायां वाचि। वदन्तु। लिखति इत्यस्य तिष्ठति इत्यस्य गच्छति, करोति, शृणोति, पतति, पृच्छति, चोरयति, चिनोति, पश्यति। अत्र पश्यन्तु। भू सत्तायां, वद व्यक्तायां वाचि, लिख अक्षर विन्यासे। अत्र सर्वत्र भागद्वयम् अस्ति। भू इति धातुः, सत्तायाम् इति तस्य अर्थः। तन्नाम सत्तायाम् इत्यर्थे भू धातुः प्रयुज्यते। व्यक्तायां वाचि वद धातुः प्रयुज्यते। अक्षर विन्यासे लिख धातुः प्रयुज्यते। गति निवृत्तौ ष्ठा धातुः प्रयुज्यते। एतेन क्रमेण अर्थः अस्माभिः ज्ञातव्यः। भू, वद, लिख, पढ़ आदि धातुएं हैं। धातुओं के आगे उनका अर्थ भी कहा जाता है। जैसे
भू सत्तायाम, पा पाने, गम्र गतो आदि। 2,000 धातवः दशसु गणेषु विभक्ताः सन्ति इति पूर्वम् उक्तं मया। के ते गणाः इति चेत् भ्वादिगणः, अदादिगणः, जुहोत्यादिगणः इत्यनेन प्रकारेण दशगणाः सन्ति। तेषां ज्ञानार्थं प्रसिद्धः कश्चन श्लोकः अस्ति, अहं तं लिखामि। सः श्लोकः एवमस्ति: भ्वाद्यदादि जुहोत्यादिः दिवादिस्वादिरेव च तुदादिश्च रुधादिश्च तनुक्र्यादिचुरादयः। श्लोकम् अहं वाचयामि, एकवारं सर्वे वदन्तु। भ्वाद्यदादि जुहोत्यादिः दिवादिस्वादिरेव च तुदादिश्च रुधादिश्च तनुक्र्यादिचुरादयः। तन्नाम भ्वादिगणः, अदादिगणः, जुहोत्यादिगणः, दिवादिगणः, स्वादिगणः, तुदादिगणः, रुधादिगणः, तन्वादिगणः, क्र्यादिगणः, चुरादिगणः एवं दशगणाः सन्ति। 2000 धातुएं 10 गणों में विभाजित की गई हैं। इस श्लोक में सभी गणों का नाम संकलित किया गया है। श्रीमन्, कश्चन संशयः। कः संशयः? पृच्छतु। भ्वाद्यदादिः इति भवेत् खलु? यथा जुहोत्यादिः, दिवादिः तथा एव। संशयः उत्तमः अस्ति। उत्तरम् एवमस्ति: जुहोत्यादिः, दिवादिः, स्वादिः अत्र सर्वत्र एकवचनरूपम् अस्ति। अत्र भ्वाद्यदादि इत्यत्र द्विवचनरूपम् अस्ति। भ्वादिश्च अदादिश्च भ्वाद्यदादि द्विवचनरूपम् अस्ति। हरिः, हरी, हरयः, हरि इति द्विवचनमस्ति। तथा अत्र भ्वादिश्च अदादिश्च भ्वाद्यदादि इति द्विवचनमस्ति। अतः विसर्गः नास्ति। ज्ञातम्? किमर्थम् एवं नाम इति चेत् भ्वादिगणः इत्युक्ते तस्य गणस्य आदौ भूधातुः अस्ति। यस्य गणस्य आदौ भूधातुः अस्ति सः गणः भ्वादिः गणः। यथा अत्रापि भवतः नाम किम्? मम नाम मंजुनाथः। मंजुनाथः एषः एकः गणः अस्ति। गणस्य आदौ मंजुनाथः अस्ति। अतः एषः गणः मंजुनाथादिगणः। मंजुनाथः आदौ यस्य सः मंजुनाथादिः गणः। कः गणः? एवमेव भू आदौ यस्य सः भ्वादिः गणः। अद आदौ यस्य सः अदादिः गणः। इदानीम् एतदेव अन्येन प्रकारेण लिखामि। प्रथमः गणः अस्ति भ्वादिगणः। प्रथमः गणः कः? भ्वादिः। भ्वादिः, भ्वादिः। द्वितीयः कः? अदादिः। अदादिः।
तृतीयः कः? जुहोत्यादिः। जुहोत्यादिः। चतुर्थः दिवादिः। पंचमः स्वादिः। स्वादिः। षष्ठः तुदादिः। सप्तमः रुधादिः। अष्टमः तन्वादिः। नवमः क्रियादिः। दशमः चुरादिः। एवं दशगणाः सन्ति। प्रथमस्य गणस्य आदौ भूधातुः अस्ति। कः धातुः अस्ति? भूधातुः अस्ति। अतः एषः गणः वादिगणः। अस्य गणस्य आदौ अद भक्षणे इति धातुः। अतः एषः गणः अदादिः गणः। कः गणः? अदादिः गणः। तृतीयः गणः अस्ति जुहोत्यादिः गणः। परन्तु जुहोतिः इति धातुः नास्ति। अत्र वस्तुतः धातुः अस्ति हु दानादनयोः इति धातुः। तस्य लट् लकारे प्रथमपुरुष एकवचन रूपं जुहोति इति भवति। अतः जुहोत्यादिः इति नाम कृतमस्ति। अस्य गणस्य प्रथमः धातुः कः? दानादनयोः। रूपं तु जुहोत्यादि जुहोति इति भवति। तदर्थं जुहोत्यादिगणः इति नाम। चतुर्थगणस्य प्रथमः धातुः अस्ति दिवु क्रीडादिषु। अस्य धातोः क्रीडा इत्यादयः बहवः अर्थाः सन्ति। दिवु क्रीडादिषु इति वदामः। पंचमगणस्य प्रथमः धातुः अस्ति शुञ् अभिशवे। शुञ्। किन्तु सु इत्यनेन स्वादिः इति अस्य गणस्य नाम। प्रथमः धातुः कः? शुञ् अभिशवे। षष्ठगणस्य प्रथमः धातुः तुद व्यथने। कः धातुः? तुद व्यथने। सप्तमगणस्य प्रथमः धातुः अस्ति रुधिर आवरणे। कः धातुः? रुधिर आवरणे। अष्टमगणस्य प्रथमः धातुः अस्ति तनु विस्तारे। वदन्तु। तनु विस्तारे। नवमगणस्य प्रथमः धातुः अस्ति क्रीं द्रव्य विनिमये। वदन्तु। क्रीं द्रव्य विनिमये। दशमगणस्य प्रथमः धातुः अस्ति चुरस्तेये। चुरस्तेये। एवं तस्य गणस्य आदौ विद्यमानं धातुं पुरस्कृत्य नाम कृतमस्ति। भ्वादिगणः, अदादिगणः इत्यनेन प्रकारेण। गण के आदि में जो धातु होता है वह गण उसी नाम से जाना जाता है। जैसे कि प्रथम गण के आदि में भू धातु है, इसलिए उस गण का नाम भू आदि भुआदि है। वैसे ही अदादि दिवादि आदि गण हैं। इदानीम् एतेषां सर्वेषामपि लट् लकारे प्रथम पुरुष एकवचन रूपं किं भवति इति जानीमः। भू धातोः रूपं भवति भवति। सर्वे जानन्ति एव। किं रूपं? भवति। अदादिः अस्य लट् लकारे प्रथम पुरुष एकवचन रूपं भवति अत्ति। खादति इत्यर्थः। कः अर्थः? खादति। तथा बालः ओदनम् अत्ति। तादृशवाक्यानि।
जुहोत्यादिः लट्लकारस्य प्रथमपुरुष एकवचन रूपम् अत्र एव अस्ति, जुहोति। दिवादिः अस्य रूपं भवति दीव्यति, दीव्यति। स्वादिः अस्य रूपं भवति सुनोति। किं रूपं भवति? सुनोति। तुदादिः अस्य रूपं भवति तुदति, तुदति। रुधादिः अस्य रूपं किञ्चित् विशिष्टं भवति रुणद्धि, रुणद्धि। गोपालः गां रुणद्धि, तादृशवाक्यानि भवन्ति। तनुविस्तारे धातोः रूपं भवति तनोति। क्रीञ् धातुः, क्रीञ् द्रव्यविनिमये, तस्य धातोः रूपं भवति क्रीणाति। चुरादिः चुरस्तेये धातुः, तस्य रूपं भवति चोरयति। किं रूपं भवति? चोरयति। एवम् एकम् एकं रूपम् अत्र दर्शितम् अस्ति। अत्र पश्यन्तु, प्रथमगणस्य, चतुर्थगणस्य, षष्ठगणस्य तथा दशमगणस्य च रूपाणि सामान्यतः समानानि भवन्ति। यथा भवति, दीव्यति, तुदति, चोरयति। वस्तुतः व्यवहारे एतेषां चतुर्णां गणानां धातूनामेव प्रयोगः अधिकः। तेषां सर्वेषां रूपसाम्यम् अपि अस्ति, अतः अस्माकं महत् सौलभ्यमपि अस्ति। अत्र सर्वत्रापि धातुः तिङ् प्रत्ययः, द्वयोः मध्ये कश्चन विकरणप्रत्ययः अपि भवति। शप् इत्यादयः विकरणप्रत्ययाः सन्ति। प्रतिगणं भिन्नः भिन्नः विकरणप्रत्ययः अपि भवति। तद्विषये अधिकं ज्ञानं वयम् अग्रिमेषु पाठेषु प्राप्स्यामः। मैं समझता हूं कि अभी तक आपने 10 गणों के बारे में एक स्पष्ट चित्र प्राप्त कर लिया है। इसके बारे में हम और जानकारी अगले पाठों में प्राप्त करेंगे। रूप यौवन संपन्ना, रूप यौवन संपन्ना, विशाल कुल संभवाः, रूप यौवन संपन्ना, विशाल कुल संभवाः, विद्याहीना विद्याहीना न शोभन्ते, विद्याहीना न शोभन्ते, निर्गन्धा इव किंशुकाः, रूप यौवन संपन्ना, विशाल कुल संभवाः, विद्याहीना न शोभन्ते, निर्गन्धा इव किंशुकाः।
ನಿರ್ಗಂಧ ಇವ ಕಿಂಶುಕಾಃ ಆ ಆ ಆ अस्मिन् सुभाषिते विद्यायाः महत्त्वं वर्णितम् अस्ति। मनुष्याः रूपवन्तः स्युः, यौवनसम्पन्नाः अपि स्युः, उत्तमे कुले जाताः अपि स्युः, परन्तु यदि ते विद्याविहीनाः भवन्ति तर्हि न शोभन्ते। अत्र सुभाषितकारः एकाम् उपमां दर्शयति। निर्गन्धा इव किंशुकाः इति। किंशुक पुष्पं दर्शनेन अत्यन्तं सुन्दरम् आकर्षकं, तथापि तत्र सुगन्धः न भवति। सुगन्धराहित्यात् सुन्दरमपि पुष्पं ग्राह्यं न भवति। एवमेव विद्याविहीनाः अपि पुरुषाः न शोभन्ते। इस सुभाषित में विद्या के महत्व का वर्णन किया गया है। मनुष्य कितना ही रूपवान हो, यौवन संपन्न हो या उत्तम कुल में जन्म लिया हो, फिर भी वह विद्यावान न होने से शोभायमान नहीं होता। जैसे कि किंशुक पुष्प आकर्षक होने पर भी गंधहीन होने के कारण सुशोभित नहीं होता। कस्मिंश्चित् ग्रामे कश्चन कृषिकः आसीत्। सः पुत्रेण सह निवसति स्म। तस्मिन् वर्षे कृषिकः क्षेत्रे बीजावापं कृतवान्। वृष्टिः अपि सम्यक् आगता, वातावरणम् उत्तमम् आसीत्। अथ कदाचित् कृषिकः पुत्रेण सह क्षेत्रं गतवान्। पुत्रः सर्वत्र परिशीलनं कृतवान्। सः पितरम् उक्तवान्, ताता, बीजानि अंकुरितानि सन्ति, वृष्टिः अपि उत्तमा अस्ति, अस्मिन् वर्षे धान्यं भूरि लभ्येत इति। किन्तु पिता उक्तवान्, पुत्र, सर्वं भाग्यायत्तम् इति। कानिचन दिनानि अतीतानि। इदानीं तु बीजानि सम्यक् अंकुरितानि सन्ति। तदा पुत्रः विश्वासेन पितरम् उक्तवान्, ताता, निश्चयेन अस्मिन् वर्षे समीचीनः फलागमः भविष्यति इति। किन्तु इदानीमपि पिता सर्वं भाग्यायत्तम् इति उक्तवान्। ततः 2-3 मासाः अतीताः। अंकुरितानि बीजानि सस्यरूपेण सम्यक् प्रवृद्धानि, तानि पुष्पितानि, अनन्तरं फलितानि अपि। इदानीं तु पूर्णविश्वासेन पुत्रः पितरम् उक्तवान्, ताता, निश्चयेन अस्मिन् वर्षे महती फलसमृद्धिः भविष्यति इति। इदानीमपि पिता सर्वं भाग्यायत्तम् इति उक्तवान्। गच्छता कालेन धान्यं सुपक्वं जातम्। धान्यसहितानि सस्यानि कर्तयित्वा गृहं नीतवन्तः। तत्र सस्येभ्यः धान्यं पृथक् कृतवन्तः। अनन्तरं तेन धान्येन पाकमपि सज्जीकृतवन्तः। कृषिकस्य गृहे सर्वे भोजनार्थम् उपविष्टवन्तः। तदा पुत्रः पितरम् उद्दिश्य उक्तवान्, ताता, पश्यतु, अस्माकं परिश्रमस्य फलं पुरतः एव अस्ति, वयमिदानीं भोक्तुं शक्नुमः इति। किन्तु तदानीमपि पिता सर्वं भाग्यायत्तम् इति उक्तवान्। पितुः मुखात् पुनः पुनः सर्वं भाग्यायत्तम् इति तदेव वचनं श्रुत्वा पुत्रः अत्यन्तं कुपितः अभवत्। सः क्रोधेन स्थालिकायाः उपरि पादप्रहारं कृतवान्। अन्नकणाः सर्वत्र विकीर्णाः अभवन्। सः भोजनम् अकृत्वा एव ततः निर्गतवान्। किन्तु किञ्चित् कालानन्तरं यदा क्रोधस्य उपशमनं जातं तदा सः ज्ञातवान् यत् पितुः वचनं सत्यमेव इति। ईश्वरेच्छां विना किमपि न भवति।
पुरतः प्रसृतेषु अपि अन्नकणेषु एकमपि खादितुं सः न शक्तः। पितुः वचनं सत्यमेव इति सः अङ्गीकृतवान्। तदा तस्य मुखादपि अप्रयत्नेन एव वाक्यं निर्गतं सर्वं भाग्यायत्तम् इति। धन्यवादः। नमो नमः। इसी के साथ यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।